अथ श्रीत्रैलोक्यमङ्गलं सूर्यकवचं। श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलमाप्नोति निश्चितं। यद्रुत्वा च महादेवो गणानामधिपो भवत्। पाठनात् धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। ॐ अस्य श्रीसूर्यकवचस्य श्रीब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीसूर्यदेवता आरोग्ययशो मोक्षार्थे पाठे विनियोगः। प्रणवो मे शिरः पातु गृणीर्मे पातु बालकं। सूर्यो व्यान्नयनं द्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे शिखां पातु हृदये भुवनेश्वरः। चन्द्रबीजं विसर्गाढ्यं पातु मे गुह्यदेशकं। त्रयक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्नि समायुक्तो वामाक्षि बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणि स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमम्। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेत् नित्यम् अरोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत् सर्वभवत्येव कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला नैव द्रष्टुमपेक्षमः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठस्त्रैलोक्यविजयी भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे भुजे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्ये मङ्गलाधिपं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। इति श्रीब्रह्मयामले त्रैलोक्यमङ्गलं नाम सूर्यकवचम्।